पुलकोद्भवचारुदेया देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्या भक्त्या नतः प्रमिददातु शुभानिशान। यस्याः प्रभावमतुलं भगवाननन्दो ब्रह्माहरस्य न हि भक्तुबलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय चा शुभमयस्य मतिं करोतु। या श्रीः स्वयं सुकृतिनां भवनेशलक्ष्मी पापात्मनां विदधीयं हृदये सुबुद्धि श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां परिपालय विश्वम्। किं वर्णयाम तव रूपमचिन्तमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु तव अद्भुतानि सर्वेषु दिव्येषु देवगणादिकेषु हेतु समस्तजगतां त्रिगुणातितोषेण ज्ञायसे हरिहरा दिविरप्यपारा सर्वाश्रयखिलमिदं जगदं सभूतमव्याकृता हि परमापतिमाद्य यस्य समस्तसुरता समुदीरणेन तृप्तिं भयाति सकलेषु मखेषु।